श्री गुरुभ्यो नमः। श्री शंकराचार्य नवावतारम विश्वेश्वरं विश्वगुरुं प्रणम्य वेदांत शास्त्र श्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो महाभ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि। गतपाठे तावत् अस्माभिः कारिकाद्वयं दृष्टम्। कारिकाद्वये तत्रापि विशेषेण या प्राक् प्रथमा कारिका आसीत् तत्र ब्रह्मणः सूक्ष्मत्वप्रतिपादकश्रुतीनां कथं समन्वयः क्रियते यदि ब्रह्मणः सर्वव्यापकत्वं सर्वगतत्वं च प्रतिपाद्यते। तत् तत्प्रति प्रश्नं कृत्वा समाधानं दत्तं। न चोर्ध्वं न चाधा इत्यादि कारिकया। उदाहरणं च तत्र हेतुश्च प्रदत्ता वियद्व्यापकत्वादिति। वियद्व्यापकत्वादित्यत्र आकाशवत् व्यापकः यतः अयं परमात्मा वर्तते तस्मादस्य अणुपरिमाणत्वं नास्ति इति एकः पक्षः। वियतः व्यापकत्वादिति समासं कृत्वा आकाशापेक्षयापि अयं श्रेष्ठः वर्तते तत्र ज्यायानाकाशादिति श्रुतिः प्रमाणम्। एतदनुसारे नाम एतत् श्रुतिद्वयप्रमाणेन ब्रह्मणः अणुपरिमाणत्वं नास्ति, ब्रह्म अयमात्मा सर्वगतः एव वर्तते इति आयातम्। तर्हि सूक्ष्मत्वं केन अभिप्रायेण तत्र तत्र प्रतिपाद्यते इति चेत् सूक्ष्मत्वं तु तत्र ब्रह्मणः अवगमः यथा घटादिपदार्थानां सुलभेन अवगमो भवति तथा तस्य अवगमो न भवति। अतः दुर्विज्ञेयत्वात् तस्य सूक्ष्मत्वादिनिरूपणं तत्र तत्र क्रियते, न तु सूक्ष्मत्वप्रतिपादकश्रुतीनां ब्रह्मणः अणुपरिमाणत्वबोधने तात्पर्यम् इति तत्र निर्धारितं। ततः परं तत्र प्रश्नः कृतः, यदि ब्रह्मैव जगतः उपादानकारणम् अस्ति तर्हि उपादान उपादेययोः उभयोरपि एकत्वात् उपादेयगत दोषाः उपादाने अपि स्युः। तर्हि अयं संसारायः सुखदुःखात्मकः गोचरतां याति, तर्हि एतत् संसारगत सुखदुःखादिकं ब्रह्मण्यपि स्यात्। यदि तथा ब्रह्मणि सुखदुःखादीनाम् उपलब्धिरस्ति तर्हि दुःखमयत्वात् ब्रह्मणः पुरुषार्थता न स्यात्। तर्हि तद् ब्रह्म प्राप्य मोक्षः प्राप्तव्यः, तेन च पुरुषार्थसिद्धिर्भवति इति ब्रह्मणः पुरुषार्थता न स्यात्। तस्मात् एवं रूपेण तत्र आक्षेपं कृत्वा न शुक्लं न कृष्णम् इत्यादि मन्त्रभागेन ब्रह्मणः संसारकारणत्वम् अस्ति चेदपि केन रूपेण अस्ति? वस्तुतः संसारस्य सत्त्वमस्ति वा? यदि मृत् घटस्य कारणीभूता अस्ति तर्हि यथा यया सत्तया मृदः अस्तित्वं वर्तते तया एव सत्तया घटस्य सत्त्वमस्ति वा? समानसत्ताकत्वमस्ति वा इति चेत् न। तत्र घटमृदोः नाम मृद्घटयोर्यथा समानसत्ताकत्वं वर्तते तथा ब्रह्मसंसारयोः समानसत्ताकत्वं नास्ति। तस्मात् यद्यपि उपादान इत्यादि कारणत्वेन व्यवहारः क्रियते तथापि जगतः सत्त्वं सत्त्वेन नास्ति। यदि जगतः सत्त्वं सत्त्वेन स्यात् तदानीम् उपादानादि कारणविचारणवेलायां तद्गतदोषाणां विचारः कथञ्चित् क्रियेतापि। किन्तु इदं तु यथा रज्जोः सर्पस्य उद्भावना उत्पत्तिर्भवति तद्वदेव ब्रह्मणः संसारः उत्पन्नः इति तावन्मात्रमेव। न हि तत्र रज्जुव्यतिरेकेण यथा सर्पस्य भानं सम्भवति तद्वदेव ब्रह्मव्यतिरेकेण संसारस्यापि भानं न स्यादिति संसारः तत्र ब्रह्मणि अध्यस्तः इति कल्पना कल्प्यते। तस्मात् कल्पितस्य पदार्थस्य सत्त्वाभावात् जगद्गत संसारगत दोषाः ब्रह्मण्यपि स्युः इति भवितुं नार्हति। तस्मात् परमपुरुषार्थ असिद्धिः इति यः दोषः आक्षिप्तः सोऽपि तत्र निराकृतः। तत्र न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न पीनं न ह्रस्वं न दीर्घं
इत्यादि रूपः यः निषेधः वर्तते सः निषेधः कदाचित् केनचित् रूपेण अज्ञानकारणात् तत्र प्राप्तः स्यात् तस्यैव प्राप्तस्य निषेधस्य अज्ञानेन अध्यस्तभावेन प्राप्तः यः भावः तस्यैव भावस्य अत्र निषेधः क्रियते अन्यथा कदाचित् कथम् अप्राप्तस्य निषेधः इति इयम् आशङ्कापि उदीयात् तस्मात् इदं तत्र कल्प्यम् तर्हि अहं ह्रस्वः अहं दीर्घः इति एवं रूपेण यो यः व्यवहारः तत्र अहं पदवाच्यः आत्मा दीर्घः ह्रस्वः इत्यादि रूपेण दीर्घत्वं ह्रस्वत्वं यद्यदारोप्यते तत्सर्वं च मिथ्याकृतमेव वर्तते तस्मात् ब्रह्मणः अथवा आत्मनः द्रव्यत्वं गुणत्वं कर्मत्वम् इति यैः येन रूपेण व्याख्यायते तेषां सर्वेषामपि पक्षाः तथैव निराकृताः भवन्ति अर्थात् एतन्निषेधात् ते सर्वेपि तत्र पक्षाः निराकृताः भवन्ति तथा च परमात्मनि न केऽपि अनर्थाः वर्तन्ते इत्येतदर्थं श्रुतिद्वयमपि तत्र उदाहृतम् किं किम् अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्चयत् इति श्रुतिः तथा च इत्याद्याश्च सर्वानर्थशून्यं परमात्मस्वरूपं प्रतिपादयन्ति तत्र अस्थूलम् अनणु अह्रस्वम् अदीर्घम् अलोहितम् इत्यादि श्रुतिः पुनः अशब्दमस्पर्शमरूपम् अव्ययम् इत्यादि श्रुतिः एवं रूपेण वेदान्तेषु अनेकाः श्रुतयः पठ्यन्ते येषु परमात्मनि न कीदृशमपि तत्र अनर्थव्रातं वर्तते इति तस्य निरूपणं कुर्वन्ति तर्हि एतावता यः अर्थः श्रुतिभिः प्रतिपादितः तमेव श्रुत्युक्तम् अर्थं स्मृतिः अनुगच्छति तत्र का स्मृतिः इति चेत् प्राग्या कारिका उक्ता तस्याः कारिकायाः एव प्रतीकम् एते उद्धरन्ति अरूपं तथा ज्योतिराकारकत्वात् इति उक्तं तत्र ज्योतिराकारकत्वात् इत्यत्र ज्योतिस्वरूपत्वात् इत्यर्थः तदेव उच्यते यत्र श्रौतस्यापि अर्थस्य न्यायेन निर्णयाय हेतुमाह ज्योतिराकारकत्वादिति अर्थात् श्रुत्या च एतावता यः अर्थः प्रतिपादितः अस्ति तस्यैव प्रतिपादितस्य अर्थस्य इदानीं स्मृतिमुखेन निरूपणं क्रियते स्मृतिश्चत्र भगवत्पादैः विरचिता कारिका एव स्मृतित्वेन परिगण्यते तत्र ज्योतिराकारकत्वादिति हेतुः प्रदत्तः ज्योतिराकारकत्वादित्यस्य स्वयं प्रकाशत्वात् अर्थात् तद्ब्रह्म न वा गुणेन न वा कर्मणा न द्रव्यस्वरूपेण तस्य तत्प्रकाशते अपितु तद्ब्रह्म सः आत्मा स्वयं प्रकाशः वर्तते ज्योतिस्वरूपः वर्तते इति एतावान् अंशः गतकक्षायां प्रतिपादितः आसीत् इदानीं तदेव अग्रे तदग्रे निरूपयिष्यते स्वप्रकाशक ज्ञान रूपत्वेन अप्रमेयत्वात् अप्रमेयत्वे घटादिवत् अप्रमेयत्वात् प्रमेयत्वे घटादिवत् जडत्वापत्तेः एतत् अप्रमयं ध्रुवम् इत्यादि श्रुतेः इत्यर्थः इदानीम् एतावता ब्रह्मणः स्वप्रकाशत्वं निरूपितं स्वप्रकाशत्वाच्च किम् आयातम् इति चेत् यतः ब्रह्म स्वप्रकाशं वर्तते तद् विज्ञानाय विज्ञानान्तरस्य साधनान्तरस्य अपेक्षा नास्ति इति कृत्वा तत् अप्रमेयं भवति प्रमेयं नाम किम् इति चेत् यत् प्रमाणेन प्रमीयते तदेव किल प्रमेयं तर्हि यस्य पदार्थस्य विज्ञानाय साधनान्तरस्य अपेक्षा वर्तते तादृशः पदार्थः प्रमेयशब्दवाच्यो भवति प्रकृते च आत्मा स्वयं प्रकाशः वर्तते इति कृत्वा स्वयं प्रकाशत्वात् तदवगमाय साधनान्तरस्य प्रमाणान्तरस्य अपेक्षा नास्ति तस्मादस्य अप्रमेयत्वम् आयातम् यदि परमात्मनः प्रमेयत्वम् उच्येत तदानीं घटादिवज्जडत्वापत्तेः अर्थात् यथा घटपटादयः पदार्थाः प्रमाणेन विषयीक्रियन्ते तेषां प्रमेयत्वादिव्यवहारः अस्ति तथा यदि ब्रह्मणः अपि प्रमेयत्वादिव्यवहारः स्यात् तर्हि घटादिवत् किं जडत्वं ब्रह्मणः अपि आपद्येत किञ्च तत्र तदानीं प्रमाणप्रमेयरूपः व्यवहारः अपि कल्पनीयः स्यात् तत्र कश्चित् प्रमाता भवेत् किञ्चित् प्रमाणं भवेत् अपरञ्च किञ्चित् प्रमेयं भवेत् यावत् पर्यन्तं प्रमाणं प्रमाता प्रमितिः इति नास्ति नाम
इति एते त्रयः तत्र विशेषाः यावत् पर्यन्तं न भवन्ति तावता न वा कस्यचित् प्रमाणत्वसिद्धिः न वा प्रमातृत्वसिद्धिः न वा प्रमेयत्वसिद्धिः एते सर्वेपि सापेक्षधर्माः त्रिषु एकस्यापि यदि उच्चारणं क्रियते तर्हि त्रयाणामपि तत्र अपेक्षा भवति प्रकृते च यदि ब्रह्मणा प्रमेयत्वमुच्येत तर्हि प्रमाणस्याप्यपेक्षा स्यात् तर्हि एतादृशप्रमाणे कस्य कृते इदं प्रमेयं कः तत्र प्रमाता इति चेत् तदानीं प्रमाणकल्प्रमाता भिन्नः तस्य साधनं किञ्चित् भिन्नं प्रमेयं च किञ्चित् भिन्नम् इति तत्र अद्वैतहानिः अपि स्यात् यदि ब्रह्मणः प्रमेयत्वम् अङ्गीक्रियेत तथा च तत्र एतदप्रमयं ध्रुवम् इति या श्रुतिर्वर्तते बृहदारण्यकोपनिषदः तादृशश्रुतिः अपि एतदर्थे एव प्रमाणीभूता भवति श्रुतेस्तु अभिप्रायः एतत् अप्रमयम् अर्थात् इदं यद्ब्रह्म न तत् कस्यचित् प्रमेयं भवति ध्रुवं शाश्वतमित्यर्थः इति श्रुत्यापि तस्य अप्रमेयत्वादि निराकरणं क्रियते तर्हि एवं रूपेण एतावता षष्ठश्लोकः निरूपितः अग्रे सप्तमश्लोकस्य सप्तमश्लोकः इदानीम् आरभ्यते ननु कस्य ब्रह्मभावः उपदिश्यते ब्रह्मणो वा अब्रह्मणो वा इति एवं रूपेण अर्थात योऽयम् अत्र प्रतिपाद्यमानः अंशः अस्ति यः ब्रह्मभावः सः कस्मै उपदिश्यते तत्र अधिकारी कः इति चेत् ब्रह्मणः एव तत्र ब्रह्मणः एव ब्रह्मभावः उपदिश्यते वा अब्रह्मणः उपदिश्यते वा इति एवं रूपेण तत्र द्विधा विकल्पः कृतः नान्त्यः तस्य जडत्वात् असत्वाच्च इति अर्थात् इदानीं ब्रह्मभावः यदि ब्रह्मणः न उच्येत तर्हि ब्रह्मभिन्नस्य उच्येत ब्रह्मभिन्नं किम् इति चेत् यद्यदस्ति तत्सर्वं ब्रह्मैव ब्रह्मभिन्नं च सर्वं जडम् असच्च वर्तते तर्हि ब्रह्मभिन्नस्य जडस्य असत्पदार्थस्य च ब्रह्मभावः उपदेष्टुमेव न शक्यते तर्हि ब्रह्मभावः अब्रह्मणः उच्यते इति अयं पक्षः ब्रह्मभिन्नस्य सकलस्यापि पदार्थस्य जडत्वेन असत्वेन च अङ्गीकारात् अथवा मिथ्यात्वेन विद्यमानत्वात् तस्य ब्रह्मभावः उपदेष्टुमेव न शक्यते तर्हि किं ब्रह्मणः उपदिश्यते वा इति चेत् यदि ब्रह्मणः एव ब्रह्मभावः उपदिश्येत तर्हि तादृशब्रह्मभावस्य किं प्रयोजनम् ब्रह्मणः ब्रह्मभावस्तु स्वतः सिद्धः एव वर्तते तर्हि तस्मिन् यस्मिन् ब्रह्मणि ब्रह्मभावः सिद्धः तस्मिन्नेव ब्रह्मणि तस्यैव ब्रह्मणः यदि ब्रह्मभावः उपदिश्येत तर्हि तादृश उपदेशस्य किं फलं तत्सार्थक्यं वा इति चेत् न तर्हि यदि प्रथमः विकल्पः स्वीक्रियेत तर्हि उपदेशस्यैव अनर्थक्यं स्यात् कुतः ब्रह्मभावस्य ब्रह्मणः स्वतः सिद्धत्वात् तर्हि किं क्रियते जीवस्य कृते उपदिश्यते वा तर्हि जीवः नाम कः इति चेत् ब्रह्मणः अभिन्नः एव खलु तर्हि जीवस्य ब्रह्मणः अभिन्नत्वात् जीवस्य यदि ब्रह्मभावः उच्येत इति यदि भवद्भिः स्वीक्रियेत तदानीं ब्रह्मणः एव ब्रह्मभावः उपदिश्यते इत्यायाति तथा च ब्रह्मणः ब्रह्मभावः उपदिश्यते इति यदि आयाति पुनः उपदेशानर्थक्यम् तर्हि तत् तृतीयः कश्चित् पक्षः कल्प्यते वा किं जीवस्तु वस्तुतः जीवो ब्रह्मैव न अन्यः कश्चित् तथापि जीवे यद्यपि ब्रह्मभावः वर्तते तथापि अविद्यारूपं किञ्चित् व्यवधानं वर्तते तेन व्यवधानेन जीवस्य ब्रह्मभावः न प्रकाशते नानुभूयते तर्हि तत् अविद्यायाः तत् अज्ञानस्य निवर्तनम् अनेन ज्ञानेन क्रियते तदर्थं जीवस्य ब्रह्मभावः उपदिश्यते अर्थात् योऽयम् उपदेशः वर्तते सः उपदेशः जीवस्य अज्ञाननिवर्तकः वर्तते
यच्च अज्ञानं जीवस्य ब्रह्मभावं प्रति व्यवधानभूतं वर्तते। तर्हि व्यवधानस्य निवर्तकं व्यवधानस्य कारणं यत् अज्ञानं तद् अज्ञानस्य निवर्तकत्वेन उपदेशस्य सार्थक्यं स्यात् खलु इति चेत् न। अविद्यानिवृत्तेः आत्मभिन्नत्वे द्वैतापत्तेः ब्रह्मणः असिद्धिप्रसङ्गात् तदुक्तं वार्तिके इति। पूर्वपक्षी इममपि प्रश्नं इममपि पक्षं निराकरोति। कथम् इति चेत् अविद्यानिवृत्ति इदानीं या या अविद्यानिवृत्तिः उपदेशेन कार्यते सा च अविद्यानिवृत्तिः कीदृशी? सा च अविद्यानिवृत्तिः तत्र वस्तुस्वरूपा वर्तते वा? अर्थात् तत् इदानीं किं तत्त्वमस्यादि वाक्यानि वर्तन्ते तैः वाक्यैः उपदेशः क्रियते। जीवा भिन्नमेव ब्रह्म वर्तते त्वं ब्रह्मैव असि इति एवं रूपेण यः उपदेशः क्रियते अयम् उपदेशः अविद्यानिवृत्तिरूपेण सार्थको भवति। तर्हि कियम् अविद्यानिवृत्तिर्नाम? सा किम् आत्मभिन्ना अविद्यानिवृत्तिर्वर्तते वा अथवा आत्मस्वरूपा एव वर्तते वा इति एवं रूपेण द्विधा तत्र विकल्पः क्रियते। तत्र यदि आत्मभिन्ना इति यदि न आत्मस्वरूपा एव यदि वर्तते अविद्यानिवृत्तिः यदि आत्मस्वरूपा एव वर्तते तर्हि तस्या निवृत्तिरेव न संभवति। यदि आत्मभिन्ना वर्तते तर्हि आत्मव्यतिरेकेण अन्यस्यापि कस्यचित् पदार्थस्य तत्र कल्पना कृता येन च अविद्यायाः तत्र सत्त्वम् अङ्गीकृतं तदानीं पुनः द्वैतापत्यमायाति। अविद्यानिवृत्तिः यदि आत्मना अभिन्ना वर्तते तर्हि तस्याः निवृत्तिरेव भवितुं नार्हति। कुतः? स्वात्मनः अभिन्नत्वादेव। यदि आत्मनः भिन्ना वर्तते तर्हि भिन्नः पदार्थः आत्मव्यतिरेकेण कश्चित् कल्पितः तर्हि आत्मव्यतिरेकेण विद्यमानस्य पदार्थस्य सत्त्वात् तत्र द्वैतापत्तिः सद्वयप्रसङ्गः आयाति। तेन च पुनः अद्वैतहानिः। तेन च अद्वितीयं यद् ब्रह्म साधयितुम् इष्यते तत् साधयितुं न शक्यते। उक्तं च तत्र तदुक्तं च वार्तिके अव्यावृत्ताननुगतं वस्तु ब्रह्मेति भण्यते ब्रह्मार्थो दुर्लभोऽत्र स्याद्वितीये सति वस्तुनि इति काचित् कारिका तत्र कारिका वर्तते। अस्याः कारिकायाः को अभिप्रायः इति चेत् अत्र ब्रह्म नाम किम् इति उक्तम्। यत् अव्यावृत्तं यच्च अननुगतं वस्तु वर्तते तदेव ब्रह्म इति भण्यते। अर्थात् अव्यावृत्तम् इत्युक्ते यस्य वस्तुनः कथञ्चिदपि व्यावृत्तिर्नास्ति केनापि धर्मेण अनुगतः नास्ति यस्मिश्च न कोऽपि धर्मी वर्तते तादृशः यः पदार्थः सः पदार्थः प्रकृते ब्रह्मशब्दवाच्यो भवति। यस्मिश्च अन्यस्य सत्ता वर्तते सत्तामात्रस्य यदि गन्धोऽपि आयाति तावता एव ब्रह्मभावः ब्रह्मार्थता दुर्लभः ब्रह्मार्थः तत्र स्यात् द्वितीये सति वस्तुनि। इदानीं यदि केनापि वस्तुना व्यावृत्तिमान् पदार्थः ब्रह्म आत्मा इति यदि उच्येत तर्हि अत्रापि व्यावर्तकः धर्मः सर्वदा द्विनिष्ठः। इदानीं नीलं पुष्पं नीलम् उत्पलम् इति उच्यते चेत् तत्र नीलम् इति यः धर्मः वर्तते सा धर्मः किं करोति? श्वेतादिभ्यः व्यावर्तयति। तर्हि योऽयं व्यावर्तकः धर्मः सः सर्वदा सापेक्षः अन्यं किञ्चित् पदार्थं निमित्तीकृत्यैव अस्य व्यावृत्तिः सिद्ध्यति। तर्हि यदि नाम व्यावर्तकत्वं नाम अन्यस्मात् किञ्चित् व्यावृत्तधर्मकं ब्रह्म इति स्वीक्रियते तदानीमपि सद्वयप्रसङ्गः आयाति। अतः किमुक्तम्? अव्यावृत्तं यद्वस्तु वर्तते तद्ब्रह्म तथा च अननुगतम् इति द्वितीयम्। अर्थात् यस्मिश्च न कोऽपि धर्मः अनुगतः यस्य च न कोऽपि धर्मी वर्तते
यदि धर्मी भावः प्रकृते कल्पेत क्वचित् कल्पेत तर्हि कश्चन धर्मः किञ्चित् कश्चित् धर्मी वर्तते तर्हि तत्रापि द्वयोः सत्त्वम् अङ्गीकर्तव्यं स्यात्। तर्हि अत्रापि यदि द्वयोः सत्त्वम् अङ्गीक्रियेत तदानीमपि अद्वितीयत्वं ब्रह्मणः अद्वितीयत्वं हीयेत। तर्हि एक यस्य पदार्थस्य न कोऽपि व्यावर्तकः पदार्थः अर्थात् यः कस्माच्चिदपि न व्यावर्तते यस्य न कोऽपि अनुगतः धर्मः न वा कस्यचित् सः धर्मी वर्तते तादृशः यः पदार्थः तादृशः यः वस्तुविशेषः वर्तते तदेव ब्रह्मपदवाच्यं भवति। यदि तस्मिन्नेव पदार्थे द्वैतस्य गन्धोऽप्यायाति तावता एव ब्रह्मार्थः दुर्लभः भवति अर्थात् तस्य तस्मिन् ब्रह्मत्वव्यवहारः कर्तुमेव न शक्यते। एवं अतः किमुक्तम् अभिन्नत्वे च उपदेश अनर्थक्यमिति उक्तम्। तर्हि एवं रूपेण अविद्यानिवृत्तिः आत्मनः भिन्ना इति यदि अङ्गीक्रियेत तर्हि सद्वितीयत्वप्रसङ्गः आयाति ब्रह्मणः अद्वैतहानिर्भवति अद्वितीयत्वहानिर्भवति। तर्हि किं स्वीकरणीयं प्रथमः पक्षः स्वीकरणीयो वा इति चेत् अविद्यानिवृत्तिः आत्मना अभिन्ना एव वा इति यदि अङ्गीक्रियेत तर्हि पुनः अभिन्नत्वे च उपदेश अनर्थक्यम् अर्थात् अविद्यानिवृत्तिः यदि परमात्मना अभिन्ना एव वर्तते तर्हि पुनः कुतः अभिन्नस्य पदार्थस्य निवृत्तिः कर्तुमेव न शक्यते इति कृत्वा एतावता वेदान्तैः यः उपदेशः क्रियते सः उपदेशः तत्र व्यर्थः एव। यतोहि अभिन्नस्य पदार्थस्य न निवृत्तिः भवितुमेव नार्हति। यदि निवृत्तिः एव भवितुं नार्हति तर्हि एतावन्ता ये उपदेशाः वेदान्तैः क्रियन्ते तेषां सर्वेषां का कथा अनर्थकाः एव स्युः। तस्मात् अविद्यानिवृत्तिः भवितुमेव नार्हति। यदि अविद्यानिवृत्तिः भवितुं नार्हति तर्हि अविद्यानिवृत्तिद्वारेण उपदेशस्य सार्थक्यं भवति तत्र उपदेशः तत्र सार्थको भवति ब्रह्मणो वा ब्रह्म तत्र जीवस्य इत्थं रूपेण उपदेशः क्रियते चेत् तावदा तस्य सार्थक्यं भवति इति वक्तुं न शक्यते। तर्हि अस्माभिः इदं सर्वं प्राक् तत्र योजनीयं कस्य ब्रह्मभावः उपदिश्यते इत्यत्र ब्रह्मणो वा अब्रह्मणो वा इति नान्त्यः तस्य जडत्वात् असत्त्वाच्च। तर्हि ब्रह्मणः उपदिश्यते वा इति चेत् ब्रह्मणः उपदेष्टुमेव न शक्यते कुतः उपदेशस्य अनर्थक्यादेव। तर्हि जीवद्वारेण उपदेशस्य सार्थक्यम् उच्यते वा इति चेत् न कुतः जीवस्य अविद्यानिवृत्तिद्वारेण उपदेशस्य यदि सार्थक्यम् उच्येत तर्हि अविद्यानिवृत्तिः किं स्वरूपा किं सा विद्यानिवृत्तिः आत्मस्वरूपो वा स्वरूपो वा अथवा तद्भिन्न रूपा वा यदि तद्भिन्नत्वं स्यात् तद्भिन्नत्वं यदि स्यात् तर्हि सद्वितीयत्वप्रसङ्गः द्वैतहानिः स्यात्। यदि तदभिन्ना स्यात् पुनरपि उपदेशस्य अनर्थक्यमेव स्यात् अभिन्नत्वे च निवृत्त्यभावात्। तर्हि किं करणीयम् इति चेत् अत्र किं परमार्थतः फलाभावम् अभिप्रैषि किं वा प्रतीतितोपि तत्र आद्यम् इष्टापत्या परिहरति इति। इदानीम् एतदुपरि पूर्वपक्षणं प्रति विकल्पद्वयम् अत्र दीयते। तत्र अर्थात् योऽयं यः उपदेशः प्रकृते वेदान्तैः क्रियते ब्रह्मभावस्य तस्य उपदेशस्य फलं किम् तस्य उपदेशस्य सार्थक्यं भवद्भिः कथं प्रतिपाद्यते इति चेत् तत्र यः फलाभावः सः फलाभावः प्रतीतितः नाम परमार्थतः अस्य फलं नास्ति इति स्वीक्रियते वा फलाभावः परमार्थतः नास्ति वा अथवा प्रतीतिमात्रेण तत्र आद्यम् इष्टापत्या परिहरति कथम् इति चेत् कारिका आगच्छति न शास्ता न शास्त्रं न शिष्यः न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्पा सहिष्णुः तदेको वशिष्ठः शिवः केवलोऽहम् इति अनया कारिकया समाधानं दीयते। न शास्ता इत्यस्य का अर्थः शास्ता नाम उपदेशकर्ता गुरुः। शास्त्रं किं यत् उपदेशस्य साधनं भवति करणं भवति तत् शास्त्रं। शिष्यः कः यस्मै उपदेशः क्रियते
तर्हि उपदेशरूप उपदेशस्य यत् कर्म भूतं भवति तत् सः शिष्यः, न शिक्षा। शिक्षा इत्यस्य उपदेशक्रिया, न च त्वं। त्वं नाम श्रोता, न चाहम्। अहम् इत्युक्ते तत्र अहं पदवाच्यः गुरुः वक्ता, न चायं प्रपञ्चः। एवं रूपेण क्रियाकारकादि विकल्परूपे विकल्पैः प्रतीयमानः प्रत्यक्षेण उपस्थापितः तत्र अयम् इति शब्दः प्रयुक्तः वर्तते। अयम् इति शब्दः सर्वदा उपस्थापितः सः तर्हि कारकरूपः यः प्रत्यक्षेण उपस्थापितः प्रपञ्चः वर्तते, सः प्रपञ्चः। एते नाम एते शिक्षा त्वम् अहं प्रपञ्चः इति एकरूपेण ये अत्र विकल्पाः प्रदर्शिताः तेषां केषाञ्चिदपि स्वरूपेण सत्त्वं नास्ति। अर्थात् शास्ता शास्त्रत्वेन तस्मस्य शास्त्रस्य श्रूयते ध्वनिः सम्यक् आगच्छति वा? आचार्य आगच्छति। तर्हि एवं रूपेण ये यावन्तः अत्र विकल्पाः प्रदर्शिताः तेषां विकल्पानां तत्त्वे समस्ति वा इति चेत् न। अतः एव यद्यपि लोके अयं गुरुः अयं शिष्यः इदं त्रम् अयोपदेशः अस्य उपदेशस्य इदं फलम् इत्यादिकं सर्वम् उच्यते, एतेषां तेषामपि विकल्पानां तत्त्वेन सत्त्वमस्ति वा इति चेत् न। इति चेत् एतानि सर्वाण्यपि अविद्या क्षणद्वयं तिष्ठामः। आचार्य आगतः। श्रूयते? आचार्य श्रूयते। अध्यासभाष्येऽपि तावत् तत्र भगवत्पादाः वदन्ति अविद्यावद्विषयाण्येव प्रत्यक्षादीनि प्रमाणानि शास्त्राणि च इति। अर्थात् एतानि यानि प्रमाणानि तथा च यानि शास्त्राणि वर्तन्ते तानि सर्वाण्यपि शास्त्राणि प्रमाणानि च कीदृशानि अविद्यावद्विषयाण्येव वर्तन्ते, तेषां किमपि वास्तविकं सत्त्वं नास्ति। तर्हि यथा यावत्पर्यन्तम् अज्ञानरूपप्रपञ्चस्य अनुवृत्तिरस्ति तावत्पर्यन्तम् एते सर्वेपि पदार्थाः सत्त्वेन प्रतीयन्ते। वस्तुतः अविद्यावद्विषयत्वमेव एतेषां वर्तते। अतः अत्रापि तदेव सर्वं यदस्माभिः तत्र अध्यासभाष्यादिषु अधीतं तत्सर्वम् अत्र योजनीयं, योजयित्वा अग्रे गन्तव्यम्। न शास्ता न शास्त्रं न शिष्या न शिक्षा इत्यादिरूपेण सकलस्यापि विकल्पात्मकस्य प्रपञ्चस्य अत्र निषेधः क्रियते। किमपि नास्ति। किं तर्हि अस्ति इति चेत् स्वस्वरूपात्मकं परमात्मनः स्वेन अभिन्नात्मकं यत् सत्त्वं वर्तते तदेव वस्तुतः वर्तते, तदेको वशिष्ठः शिवः केवलोऽहम्। तर्हि तादृशः एकः अवशिष्टः द्वितीयः शिवः अहम् इति एवं रूपेण तत्र योजना कर्तव्या। मम सत्त्वं तेनैव रूपेण अस्ति, न च शास्त्रत्वेन न वा शास्त्रत्वेन शिष्यत्वेन वा गुरुत्वेन वा। एते सर्वेपि विकल्पाः अज्ञानकल्पिताः। वास्तविकं सत्त्वं च केन रूपेण शिवत्वेन एकत्वेन च वर्तते। तर्हि एते सर्वेपि ये विकल्पाः प्रतीयन्ते तेषां विकल्पानाम् अविद्याकल्पितत्वात् विकल्पासहिष्णुत्वाच्च अस्माकम् एकत्वम्। अत्र हेतुः दत्तः विकल्पासहिष्णुः इति। विकल्पासहिष्णुत्वात् एकत्वं वर्तते। कः अर्थः इति चेत् स्वस्वरूपात्मकं परमात्मनः जीवेन
अभिन्नात्मकं यत् स्वरूपं वर्तते तस्मिन् परमात्मस्वरूपे न केऽपि तत्र विकल्पाः वर्तन्ते। अर्थात् तत्र विकल्पासहिष्णुत्वं नाम परमात्मनः स्वरूपे न केऽपि तत्र विकल्पाः सम्भवन्ति। तर्हि अहं शास्ता, इदं शास्त्रम्, अयं शिष्यः इत्येवं रूपेण तत्र अहं शिष्यः अहं गुरुः इत्येवं रूपेण वा ये यावन्तः तत्र व्यपदेशाः वर्तन्ते तत्र सर्वत्रापि अहं पदवाच्येन आत्मना अभेदमादाय एते सर्वेपि तत्र व्यवहाराः प्रतीयन्ते। तदानीम् अहं शास्ता इत्येवं रूपेण यदि व्यवहारं करोमि तर्हि शास्त्रत्वञ्च मदभिन्नम् इत्येवं रूपेण साक्षात् शब्देन अर्थः लभ्यते। अहं पदवाच्यश्च तत्र आत्मा, तर्हि तस्मिन् आत्मनि शास्त्रत्वम् इति कश्चन धर्मः अस्ति वा इति चेत् निर्धर्मके आत्मनि वस्तुस्वरूप नाम वा परमार्थतः शास्त्रत्वं वा शिष्यत्वं वा न केऽपि तत्र धर्माः भवितुमर्हन्ति। कुतः एते सर्वेपि प्रपञ्चकृतविकल्पाः परमात्मनि न केऽपि विकल्पाः सन्ति इति कृत्वा विकल्पासहिष्णुत्वात् एकत्वम् अवशिष्टत्वं शिवत्वं केवलत्वं च परमात्मनः आत्मनः वर्तते इति अवगन्तव्यम्। पंक्तिं पश्यामः। न शास्ता शास्ता उपदेशकर्ता गुरुः, शास्त्रम् उपदेशकरणं, शिष्यः उपदेशकर्म, शिक्षा उपदेशक्रिया, त्वं श्रोता अहं वक्ता, अयं सर्वप्रमाण सन्निधापितः प्रपञ्चः देहेन्द्रियादिः अनर्थः परमार्थतः नास्ति। तर्हि एतावत्पर्यन्तं शास्ता शास्त्रं शिष्या शिक्षा अयं सर्वोपि अनर्थभूतः एव सर्वोपि व्यवहारः। एतस्य पारमार्थिकं सत्त्वं नास्ति, परमार्थतः एतेषां नास्ति। द्वितीयं निराकरोति स्वरूपेति अयमर्थः। स्वरूपावबोधः विकल्पासहिष्णुः इति अयमर्थः। यद्यपि अविद्यानिवृत्तिः आत्मानात्मा आत्मा वा अनात्मा वा इत्यादि विकल्पने किमपि फलं निरूपयितुं न शक्यते, तथापि स्वरूपावबोधः विज्ञानफलमनुभूयते इति। एवं तत्र विकल्पः कृतः आसीत्, तत्र अविद्याख्येयम् अविद्यानिवृत्तिर्नाम इति। तत्र अविद्यानिवृत्तिः आत्मनः अभिन्ना वा अथवा तद्भिन्ना वा इति चेत् एतत् प्रति एकं सामान्यरूपेण एकः कश्चन न्यायः वर्तते। किमित्युक्ते सर्वत्रापि विकल्पः तर्कसङ्गतः तत्र भवेत्। मया इत्थं विकल्पः कृतः अतः इत्थमेव समाधानं देयमिति नास्ति। कदाचित् कार्यं दृश्यते चेत् तदनुरूपेण फलं जातं, कार्यं सिद्धं, तर्हि तस्य कार्यस्य केन रूपेण उत्पत्तिः कथं कार्यसम्भवः इति विषये अस्माभिः यदा कारणान्वेषणं करणीयं तदानीम् उत्पन्ने कार्ये तदनुकूलस्तत्र तर्कः योजनीयः। मया तु इत्थं तर्कः कृत्वा स्थापितः वर्तते, इत्थं विकल्पः कृतः अस्ति, एतद् विकल्पानुसारेण कार्यं भवेदिति न। यथा कार्यम् अस्ति तदनुसारेण तत्र अस्माभिः तत्र कारणान्वेषणं करणीयं। तत्र सामान्यतः अर्थापत्तिस्थले पीनो देवदत्तः दिवा न भुङ्क्ते इत्यत्र दिवाभुञ्जानस्य देवदत्तस्य यदि पीनत्वम् अनुपपन्नं तर्हि तत्र रात्रिभोजनादिकं तदनुकूलतया कल्प्यते। यतोहि रात्रिभोजनं विना पीनत्वं भवितुं नार्हति, अतः रात्रिभोजनं तत्र कल्पनीयं। दिवा तु अयं भोजनमेव न कुरुते, तर्हि दिवाभोक्तृत्वं प्राग् निराकृतं, यच्च पीनत्वं प्रति कारणं भवितुमर्हति स्म तत् प्राग् निराकृतं। तर्हि पीनत्वं यथा स्यात् तथा अस्माभिः तत्र कारणकल्पना करणीया। किन्तु अत्र अविद्यानिवृत्तिः परमात्मनः प्राप्तिस्तु सिद्धा वर्तते। तर्हि इयम् अविद्यानिवृत्तिः कथं भवति इति एतदर्थं किं तत्र कारणं, कथं तत्र विकल्पः भवद्भिः करणीयः इति फलानुसारेण तत्र करणीयः। इदानीं किमस्ति, तत्र कश्चन देवदत्तः स्वमित्रैः सह अरण्यं गतः, तत्र च मित्रैः परित्यक्तः। मित्राणि तु ग्रामे आगतानि, देवदत्तस्तु अरण्ये एव तत्र अवशिष्टः। किन्तु कालान्तरे देवदत्तः ग्रामं प्राप्नोति।
तदानीं कश्चित् यदि पृच्छेत् भोः देवदत्ता भवान् कथम् आगतः पद्भ्यां वा अथवा केनचित् साधनेन आगतः यदि देवदत्तस्य पङ्गुत्वमस्ति तर्हि पद्भ्याम् आगतः इति विकल्पः सम्भवति वा वाहनेन अथवा कथञ्चित् साधनेन आगतः इति चेत् तस्मिन् निर्जने वने कथं साधनत्वकल्पना तर्हि साधनेन आगतो वा पद्भ्याम् आगतो वा इति रूपेण यः तत्र विकल्पः कृतः सः विकल्पः देवदत्तस्य ग्रामं प्रति आगमनं प्रति तद् युज्यते वा न युज्यते तदर्थं किं करणीयं देवदत्तस्य तु ग्रामागमनं दृष्टम् इदं कार्यं सम्पन्नं वर्तते तर्हि देवदत्तस्य ग्रामं प्रति आगमनं प्रति किं कारणं भवितुमर्हति इति तदनुकूलस्तत्र तर्को वा तदनुकूलं नाम किञ्चित् विकल्पादिकं यदि भवद्भिः क्रियते तर्हि तदनुकूलः एव कल्पनीयः यतोहि कार्यं तु सिद्धं वर्तते देवदत्तस्य ग्रामप्राप्तिस्तु जाता तर्हि कथम् इति चेत् किञ्चित् तत्र कल्पना करणीया कथञ्चित् तत्र यथा भागवतादिषु अयं कस्यचित् ब्राह्मणस्य कथा आयाति सः अरण्ये गत्वा पुत्रप्राप्तिवरं लभते ऋषीणां सकाशात् तत्र गोकर्णादिकथा यदा आयाति तदानीं तद्वदेव अस्यापि कदाचित् महात्मनां तत्र उपलब्धिः स्यात् तेन च अस्य पङ्गुत्वं दूरीकृतं स्यात् पादयोः सञ्चालनं यथा स्यात् तथा केनापि ऋषिणा वरः प्रदत्तः स्यात् इति तत्र कल्पनीयम् अन्यथा कदाचित् तत्र तस्मिन् मार्गे एव यतोहि विलम्बेन आगमनं दृष्टम् अतः वने कश्चन लब्धः अश्वचालकः यश्च एनम् आनीय ग्रामं प्रति त्यक्तवान् स्यात् इति एवं रूपेण अर्थात् कार्यं यदि सिद्धमस्ति तर्हि तदनुकूलस्तत्र अस्माभिः कारणकल्पना करणीया इत्थं न मया तु कारणमित्थं निश्चितमस्ति देवदत्तस्य यदि आगमनं भवेत् तर्हि पद्भ्यामेव भवेत् तस्य पङ्गुत्वम् अस्ति वा न वा इति अविचार्य यदि पद्भ्यामेव आगमनं भवेदिति विकल्पः यदि भवद्भिः क्रियते तर्हि तादृशविकल्पस्य पुनः विकल्पत्वम् अथवा स्वीकारता लोके न भवति तर्हि तद्वदेव अविद्यानिवृत्तिः कथं तत्र अविद्यानिवृत्तिश्च स्वात्मभिन्ना वा अभिन्ना वा इति एवं रूपेण ये भवद्भिः विकल्पाः कृताः ते सर्वेपि देवदत्तन्यायेन निराकृताः तर्हि अविद्यानिवृत्तिरूपं फलं तु दृष्टं तर्हि अविद्यानिवृत्तिरूपफलं दृष्टं ब्रह्मभावोऽपि दृष्टः स च ब्रह्मभावः कस्य अविद्यानिवृत्ति कथम् इति फले सिद्धे कथं तत् सम्भवति इति भवद्भिः तत्र योजनीयम् यद्यपि अविद्यानिवृत्तिः आत्मानात्मा वा इत्यादि विकल्पने किमपि फलं निरूपयितुं न शक्यते तथापि स्वरूपावबोधो विज्ञानफलम् अनुभूयते अविद्यानिवृत्तिः कथं भवति आत्मभिन्नतया अविद्यानिवृत्तिः आत्मभिन्ना वा आत्मनः भिन्ना वा इति एवं रूपेण तत्र विकल्पानाम् अस्माभिः यदि कदाचित् निरूपणं कर्तुं न शक्यते अर्थात् तत् सार्थक्यमपि नास्ति तादृशनिरूपणं तथापि तत्त्वमस्यादि उपदेशात् जीवस्य ब्रह्मणः अभेदः स्वस्वरूपानुभवः तत्र दृष्टः तादृशं फलं दृष्टं न च एतत् कथमिति विकल्पनीयम् सर्वद्वैतोपमर्देन विकल्पासहिष्णुत्वात् तर्हि कथं तत्त्वमस्यादिभिः वाक्यैः अस्य ब्रह्मभावः विज्ञानफलं यदनुभूयते तत् कथं तत्प्रति विकल्पः न च एतत् कथमिति विकल्पनीयं तत्प्रति पुनः विकल्पः कर्तुं न शक्यते न करणीयश्च एकं क्षणम् तर्हि इदं कथमिति न वक्तव्यं कुतः यतः परमात्मनः स्वरूपनिरूपणकाले एव अस्मिन् परमात्मनि न केऽपि विकल्पाः सम्भवन्ति ये च लोके अनुभूयन्ते विकल्पाः ते सर्वेपि अविद्याकल्पिताः स्वस्वरूपावबोधेन तु एते सर्वेपि विकल्पाः स्वयमेव निराकृताः भवन्ति इति सिद्धं श्रुत्या प्रतिपादितम् अनुभूतं च वर्तते तर्हि यस्मिन् नाम यः अर्थः प्रत्यक्षेण सिद्धः वर्तते प्रत्यक्षेण सिद्धे अर्थे तत्र अनुभवविरुद्धः कश्चन तर्कः तत्र न योजनीयः न हि दृष्टे
अनुपपन्नं नाम अर्थात् प्रत्यक्षेण यदि कश्चन विषयः सिद्धः वर्तते तत्र प्रत्यक्षविरुद्धः कश्चन तर्कः भवद्भिः आश्रियते तेन प्रत्यक्षेण ज्ञातस्यैव विषयस्य निराकरणं कर्तुम् इष्यते चेत् तादृशतर्कस्य किं प्रामाण्यं नास्ति। तद्वदेव अत्रापि यदि श्रुत्या अनुभवेन च यः अर्थः निश्चितः वर्तते तस्मिन् अर्थे पुनः तद् विरुद्धस्तर्कः न प्रसरति। तदर्थं च अस्माभिः ब्रह्मसूत्रस्य तर्काप्रतिष्ठानाधिकरणं वर्तते तद्द्रष्टव्यं। तथा च तत्र भगवत्पादानाम् उक्तिरपि अस्ति दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयताम्। यः दुस्तर्कः अर्थात् श्रुतिविरुद्धः यः तर्कः वर्तते तस्मात् सा तादृशस्तर्कः त्यज्यतां श्रुतिमान् यः तर्कः वर्तते सः अनुसन्धीयताम्। तर्हि श्रुतिविरोधी अनुभवविरोधी च यः तर्कः भवति तादृशतर्कस्य प्रतिष्ठा एव नास्ति। तादृशतर्कस्य प्रामाण्यं नाम तादृशतर्केण किमपि साधयितुम् इष्यते चेत् तस्य सिद्धस्य वस्तुनः प्रामाण्यं स्वीकर्तुं न शक्यते। नमः इत्येषः परमार्थः इति तत्र तथा च श्रुतिः श्रुतीति एषः कारिका वर्तते गौडपादकारिका वर्तते। अस्याः कारिका नाम तत्र भगवत् तत्र आदिमूलत्वात् श्रुति तत्र व्यपहारः वर्तते तस्यापि कारिका न निरोधः न उत्पत्तिः न बद्धः न च मुमुक्षुः न वै मुक्तः इत्येषः परमार्थः। प्रायः वारं इत्थं समस्या जायते भवतु। हाँ यः कः अर्थः न निरोधः न निरोधः इत्युक्ते ब्रह्मज्ञानेन प्रपञ्चस्य नाशो भवति प्रपञ्चस्य इति। तर्हि यः निरोधः न च उत्पत्तिः प्रपञ्चस्य उत्पत्तिर्भवति। अस्मिन् प्रपञ्चे च जनाः जायन्ते ते च केनचित् कर्मणा बद्धाः न च साधकः तथा च यः बद्धः सः वेदान्तोपदेश साधनैः मुच्यते। तर्हि तस्य साधकत्वं यद्वर्तते तत् न मुमुक्षुः मुमुक्षुत्वम् अर्थात् यः मोक्षं प्राप्तुमिच्छति सः मुमुक्षुः यः मोक्षं प्राप्तवान् सः मुक्तः। तर्हि निरोधः संसारोत्पत्तिः न निरोधः प्रपञ्चस्य नाशः उत्पत्तिः प्रपञ्चस्यैव उत्पत्तिः बद्धः प्रपञ्चोत्पत्त्यनन्तरमत्र कर्मणाम् अनुभवार्थं प्रपञ्चं प्रति पुनः पुनः जननमरणचक्रे बन्धनं प्रकृते किं बन्धः न साधकः तस्मात् बन्धात् विमुक्तये यः साधनानि अनुतिष्ठति सः साधकः मुमुक्षुः मोक्षार्थी मुक्तः यस्य कर्माणि सर्वाणि समाप्तानि तादृशः मुक्तः इति। एवं रूपेण यो यः व्यवहारः शास्त्रेषु अथवा व्यवहारेषु उपलभ्यते स सर्वोऽपि व्यवहारः कीदृशः मिथ्याभूतः एव वर्तते। तथा च संसारस्य किमपि नाशो भवति उत्पत्तिर्भवति कश्चित् बद्धः अस्ति अपरश्च कश्चन साधकः वर्तते कश्चन मुमुक्षुः अस्ति अयं च मुक्तः इति। एवं रूपेण यो यः व्यवहारः स सर्वोऽपि अविद्याकृतः मिथ्यारूपः एव वर्तते। तर्हि किम् इति चेत् परमात्मनः यथार्थस्वरूपत्वं स्वरूपं परमा नाम परमात्मना या सत्ता यत् चैतन्यं वर्तते तदेव तत्र परमार्थता तदेव तत्र परमात्मनः सत्त्वमेव तत्र परमार्थं। तद्व्यतिरेकेण अन्यः यो यः विकल्पः लोके अनुभूयते कल्प्यते वा स सर्वोऽपि मिथ्या एव वर्तते।
तर्हि इदं सर्वं विकल्पादिकं तत्र ये अनुभूयन्ते ते सर्वेपि तत्र मिथ्याभूताः। ब्रह्म वा इदमग्र आसीत् तदात्मानमेव अवेद अहं ब्रह्मास्मि इति तस्मात् तत्सर्वम् अभवत् इति बृहदारण्यकश्रुतिः। एषा श्रुतिः किं वक्ति? पूर्वमपि ब्रह्मस्वरूपस्य सतः जीवस्य ज्ञानात् ब्रह्मभावं दर्शयति। ब्रह्म वा इदमग्र आसीत्। इदानीं यद्यद् दृश्यमानम् अज्ञानकल्पितं वा अथवा येषाम् अज्ञानेन नाम अयं प्रपञ्चः अज्ञानकल्पितः इति येषाम् अनुभवः जातः तेषाम् अथवा संसारे सत्यत्वदृष्टिर्येषां वर्तते तेषां वा यः अनुभवः तदनु तत्प्रति उच्यते इदं सर्वं किं प्राक् ब्रह्मैव आसीत्। अनन्तरं च ब्रह्मज्ञानेन पुनः अहं ब्रह्मास्मि इत्येव अन्ते गत्वा उपलभ्यते। तर्हि प्राग् यस्य ब्रह्मभावः आसीत् तस्यैव पुनः ब्रह्मभावता प्राप्तिः श्रुत्यापि दर्श्यते। तर्हि आदौ अपि अज्ञानस्य अज्ञानत्वेन सत्वं नासीत्, अग्रेपि अज्ञानस्य अज्ञानत्वेनैव सत्वं न भविष्यति। तर्हि आदावन्ते च यन्नास्ति वर्तमाने तर्हि मध्यवस्थायाम् अनुभूयमानं यदज्ञानं तत्सर्वम् अज्ञानमित्युक्ते अनुभूयमानः यो यः प्रपञ्चः येन रूपेण अनुभूयते तस्य तेन रूपेण सत्वं नास्ति। यदि सत्वं वक्तव्यं तर्हि तस्य ब्रह्मात्मना एव वर्तते। यतोहि प्राक् सर्वं ब्रह्मैव आसीत् अनन्तरं च सर्वं ब्रह्मैव भविष्यति। अहं च प्राक् ब्रह्मैव आसम् अग्रेपि ब्रह्मज्ञानेन अहं ब्रह्मैव भविष्यामि इति पूर्वं यस्यैव ब्रह्मभावः आसीत् तस्यैव जीवस्य ज्ञानेन ब्रह्मभावो भवति इति सर्वं द्वैतं वारयति श्रुतिः। तथा च एवं रूपेण क्रियाकारकादि रूपः यः द्वैतप्रपञ्चः अनुभूयते तस्य द्वैतप्रपञ्चस्य वास्तविकसत्त्वमेव नास्ति। सर्वस्यापि ब्रह्ममयत्वात् सर्वस्यापि ब्रह्मस्वरूपत्वात् इति एषा श्रुतिः वारयति। तथा च न शास्ता न शास्त्रं न शिष्यः इत्यादि कारिकयः ये वा यावन्तः अत्र विकल्पाः संसारे अनुभूयन्ते उपलभ्यन्ते तेषां तत्त्वेन सत्त्वं नास्ति। ते सर्वेपि अविद्याकल्पिताः। तत्प्रति अनेकानि तत्र प्रमाणानि अविद्यावद्विषयाणि शास्त्राणि च इति तत्र अध्यासभाष्यस्य पङ्क्तिः अनया कारिकया योजनीया। तदनुसारेण समन्वयः करणीयः। इत्थञ्च निर्दिष्टः यः अत्र भागः आचार्यैः प्रदत्तः तावान् मया अत्र पाठितः वर्तते। इतः परं पाठिते अंशे यदि केऽपि भवतां प्रश्नाः सन्ति भवद्भिः प्रष्टुं शक्यते।